నమస్తే శ్రీమద్ భగవద్గీత పారాయణ అభ్యాసంలో ఈరోజు సాంఖ్యయోగంలో ఇరవై ఐదవ శ్లోకం నుండి ముప్పై ఆరవ శ్లోక వరకు చూద్దాం అవ్యక్తోయమచిత్యోయం అవ్యక్తోయమచిత్యోయం అవికార్యోయముచ్యతే अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं तस्मादेवं विदित्वैनं नानुषोचितुमर्हसि नानषोचितुमर्हसि अव्यक्तोऽयमचिन्त्योऽयम् अविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अव्यक्तोऽयमचिन्त्योऽयमविकार्योऽयमुच्यते तस्मादेवं विदित्वैनं नानुशोचितुमर्हसि अथ चैनं नित्यजातम् अथ चैनं नित्यजातम् नित्यं वा मन्यसेमृतं नित्यं वा मन्यसेमृतं तथापित्वं महाभाहो तथापित्वं महाबाहो नैनं शोचितुमर्हसि नैनं शोचितुमर्हसि अथ चैनं नित्यजातं नित्यं वा मन्यसे मृतं तथापि त्वं महाबाहो नैनं शोचितुमर्हसि अथ चैनम नित्य जातम नित्यम वा मन्यसे तथा पित्वम महाबाहो नैनं शोचितु अर्हसि जातस्य हि ध्रुवो मृत्युः जातस्य हि ध्रुवो मृत्युः ध्रुवम जन्म मृतस्य च ध्रुवम जन्म मृतस्य च तस्मादपरिहार्येर्थे परिहार्येर्थे तस्माद परिहार्येर्थे नत्वं शोचितु नत्वं शोचितु जातस्य हि ध्रुवो मृत्युः ध्रुवम् जन्म मृतस्य च तस्मादपरिहार्येर्थे न त्वं शोचितुमर्हसि जातस्य हि ध्रुवो मृत्युः ध्रुवम् जन्म मृतस्य च तस्माद परिहार्येतेनत्वम शुचितु मर्हसि अव्यक्तादीनि भूतानि अव्यक्तादीनि भूतानि अव्यक्ता व्यक्तमध्यानि भारत व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव अव्यक्तनिधनान्येव तत्र का परिदेवना तत्र का परिदेवना अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधनान्येव तत्र का परिदेवना अव्यक्तादीनि भूतानि व्यक्तमध्यानि भारत अव्यक्तनिधानां नेवा तत्र का परिदेवना आश्चर्यवत् पश्यति कश्चिदेनं आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद्वदति तथैव चान्यः आश्चर्यवद्वदति तथैव चान्यः आश्चर्यवच्चैन मन्यः शृणोति आश्चर्यवच्चैन मन्यः श्रुत्वाप्येन वेदन चैव कश्चित् श्रुत्वाप्येन वेदन चैव कश्चित् आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद्वदति वदति तथैव चान्यः आश्चर्यवच्चैनमन्यशृणोति श्रुत्वाप्येन वेदना चैव कश्चित् आश्चर्यवत् पश्यति कश्चिदेनम् आश्चर्यवद्वदति तथैव चान्यः आश्चर्यवच्चैनमन्यशृणोति श्रुत्वा चैव कश्चित् देही नित्यमवध्योऽयम् देही नित्यम अवध्यो देहे सर्वस्य भारत देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि त्वं शोचितुमर्हसि देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि देहि नित्यमवध्योऽयं देहे सर्वस्य भारत तस्मात् सर्वाणि भूतानि न त्वं शोचितुमर्हसि स्वधर्ममपि चावेक्ष्य स्वधर्ममपि चावेक्ष्य नविकं पितुमर्हसि नविकं पितुमर्हसि धर्म्याद्धियुद्धाच्छ्रेयोन्यत् धर्म्याद्धियुद्धाच्छ्रेयोन्यत् क्षत्रियस्य न विद्यते क्षत्रियस्य न विद्यते स्वधर्ममपि चावेक्ष्य न विकम्पितुमर्हसि धर्म्याधि युद्धाच्छेयो न्यत् क्षत्रियस्य न विद्यते स्वधर्ममपि चावेक्ष्या नमिकंपितु मर्हसे धर्म्याधि क्षत्रियस्य न विद्यते यद्रच्छया चोपपन्नं यदृच्छया चोपपन्नम् स्वर्गद्वारमपावृतम् स्वर्गद्वारमपावृतम् सुखिनक्षत्रियाः पार्थ सुखिनक्षत्रियाः पार्थ लभन्ते युद्धमीदृशं लभन्ते युद्धमीदृशम् यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनक्षत्रियाः पार्था लभन्ते युद्धमीदृशं यदृच्छया चोपपन्नं स्वर्गद्वारमपावृतं सुखिनक्षत्रियाः पार्था लभन्ते युद्धमीदृशम् अथ चेत्त्वमिमं धर्म्यम् अथ चेत् त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि हित्वा वाप्स्यसि अथ चेत्त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि ततः स्वधर्मं कीर्तिं च हित्वा पापमवाप्स्यसि अथ चेत् त्वमिमं धर्म्यं सङ्ग्रामं न करिष्यसि

सम्भावितस्य च कीर्तिः सम्भावितस्य च कीर्तिः मरणादतिरिच्यते मरणादतिरिच्यते अकीर्तिं चापिभूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य च कीर्तिः तिरिच्यते अकीर्तिं चापि भूतानि कथयिष्यन्ति ते व्ययां सम्भावितस्य चरिच्यते भयाद्रणादुपरतं भयाद्रणादुपरतं मस्यन्ते त्वां महारथाः मन्स्यन्ते त्वा महारथाः येषां च त्वं बहुमतो येषां च त्वं बहुमतो भूत्वा यास्य शिलाघवं भूत्वा यास्य शिलाघवम् भयाद्रणादुपरतम् मंस्यन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यास्य शिलाघवं भयाद्रणादुपरतं मंस्यन्ते त्वां महारथाः येषां च त्वं बहुमतो भूत्वा यास्य शिलाघवम् अवाच्यवादांश्च बहून् अवाच्यवादांश्च बहून् वदिष्यन्ति तवाहिताः वदिष्यन्ति तवाहिताः निन्दन्तस्तव सामर्थ्यं निन्दन्तस्तव सामर्थ्यम् ततो दुःखतरं नु किं ततो दुःखतरं नु किम् अवाच्यवादांश्च बहून् तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् अवाच्यवादांश्च बहून् तवाहिताः निन्दन्तस्तव सामर्थ्यं ततो दुःखतरं नु किम् ॐ शान्ति शान्ति शान्तिः श्रीकृष्णार्पणमस्तु